ओके, इदानीं प्रकृतमनुसरामः। इदानीं भाष्ये प्रथमपुटे यद्यभविष्यत् इदमिव यज्ञास्यत विज्ञानाभावान् नास्तीति तावत्पर्यन्तं पठितम्। तत्र किं नाम तत्त्वम् इत्यारभ्य सतः सद्भावः असतस्य असद्भावः इत्युक्तम्। तत्र अवान्तरप्रश्नः जातः, यथा सत्पदार्थः प्रमाणेन गृह्यते तथा असत्पदार्थोऽपि प्रमाणेन गृह्यते वा इति प्रश्नः। असत्पदार्थस्य प्रमाणेन कथं ग्रहणम्? तत्र एते कथयन्ति, यथा सत्पदार्थस्य ग्रहणं तथैव असत्पदार्थस्यापि इति। स एव न्यायः। सत्पदार्थस्य ग्रहणं कथं भवति इत्युक्तौ केवलम् इन्द्रियार्थसन्निकर्षेण इति नास्ति। इन्द्रियार्थसन्निकर्षेण उत्पन्नं यत् ज्ञानं तदा विद्यते इति भाति। इदानीम् असत्पदार्थस्य तत्र तादृशं ज्ञानं नोत्पद्यते इति कृत्वा नास्ति। लोके एव तथैव वदामः। सत्त्वेपि नास्ति इति वदामः। केन हेतुना? न ज्ञायते इति हेतुना। अतः तदेव तत्र कारणम् इति तत्र कथयन्ति। यद्यभविष्यत् तर्हि इदमिव व्यज्ञास्यत। इदमिव इत्युक्तौ विद्यमानपदार्थस्य व्यज्ञास्यत प्रयोगः। व्यज्ञास्यत विज्ञानाभावान् नास्ति। एवं प्रमाणेन सति गृह्यमाणे तदिव यन्न गृह्यते तन्नास्ति। तत्र आलोकस्य सहायं गृहीत्वा आलोकसद्भावे इतरकारणानां च सद्भावे तत्र यदि विद्यमानः यदि पदार्थः गृह्यते तर्हि सदित्युच्यते, यदि न गृह्यते तर्हि नास्ति इत्युच्यते इति कथयति। तद्वत् प्रमाणेनापि एवमेव इति वदति। एवं प्रमाणेन सति गृह्यमाणे तदिव यन्न गृह्यते तन्नास्ति। यद्यभविष्यत्, पुनः तदेव वाक्यं, यद्यभविष्यत् इदमिव विज्ञास्यत विज्ञानाभावान् नास्ति इति। अन्ततः गत्वा वदति, तदेवं सतः प्रकाशकं प्रमाणम् असदपि प्रकाशयति। सतः प्रकाशकं प्रमाणं स्यात्, असतः प्रकाशकं कथं प्रमाणं स्यात् इत्यत्र सतः यथा प्रकाशकं प्रमाणं तथा असतोपि प्रकाशकम् इति। स च खलु षोडशधा व्यूढम् उपदेक्ष्यते। सच्च खलु षोडशधा व्यूढम् उपदेक्ष्यते। तत्र तासां खल्वासां सद्विधानां विधानम् इति स्यादिति। सतां विधानं सत्पदार्थानां विधानम् इति स्यादिति। अहं दृष्ट्वा वदामि। प्रमाणप्रमेयसंशय वदतु। इति तत्र चतुर्धा विभागः क्रियते चेत् सौलभ्यं स्यात्। प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयवतर्क निर्णयवाद जल्प वितंडा
हेत्वाभासचलजादि निग्रहस्थानानां तत्त्वज्ञानान् निःश्रेयसाधिगमः इति सूत्रम्। तत्र अग्रे कथयति निर्देशे यथावचनं विग्रहः। कोऽर्थः? निर्देशे यथावचनं विग्रहः। यथावचनं विग्रहः मीन्स् as applicable इति अस्माभिः ग्राह्यं। यथावचनम् इत्युक्तौ तत्र पदार्थः अत्र द्वन्द्वसमासः खलु। प्रमाणप्रमेयसंशयप्रयोजन इति तत्र द्वन्द्वसमासः। कीदृशो द्वन्द्वः? इतरेतरद्वन्द्वः। तत्र इतरेतरद्वन्द्वे रामश्च कृष्णश्च रामकृष्णौ इत्येवं वदामः। अत्र तद्वत् अत्रापि किं कर्तव्यम्? एकवचनेन वक्तव्यं वा बहुवचनेन वक्तव्यं वा? नहीं तथा नास्ति। तत्र प्रमाणस्य एकवचनेन निर्देशः कर्तव्यो वा बहुवचनेन वा? प्रमेयस्य एकवचनेन कर्तव्यो। संशयः इति एकमेव स्यात्, परन्तु तत्र प्रमाणचतुष्टयम्, अतः प्रमाणानि इति वक्तव्यम्। तत्र कथं निर्देशः कर्तव्यः ज्ञातं वा? तदर्थम् एवं विग्रहः उच्यते। निर्देशे यथावचनं विग्रहः। यथावचनं विग्रहः। तत्र इदानीं प्रमाणस्य द्वैविध्यमेव यदि स्यात् तर्हि प्रमाणे इति वक्तव्यम्। यदि चातुर्विध्यं स्यात् तर्हि प्रमाणानि इति वक्तव्यम्। तदर्थं वदति निर्देशे यथावचनं विग्रहः कर्तव्यः। यदा विग्रहः प्रदर्श्यते तदा तत्र निर्दिष्टः पदार्थः यद्विधो भवति तद्विधः प्रयोगः। निर्देशे यथावचनं विग्रहः। अग्रे चार्थे द्वन्द्वसमासः। सामान्यतः चार्थे द्वन्द्वसमासः। अनन्तरं प्रमाणादीनां तत्त्वमिति शैशिकी षष्ठी। शेषे षष्ठी कर्मणि षष्ठी इति द्विविधा। अत्र शैशिकी षष्ठी ग्राह्या। तद्वक्तव्यं तन्नास्ति। अनन्तरं तत्त्वस्य ज्ञानं निःश्रेयसाधिगमः इति च कर्मणि षष्ठ्यौ। तत्र तु कर्मणि षष्ठी, अत्र तु शेषे षष्ठी इति उच्यते। तस्य इदानीं प्रवेशः मास्तु। ते एतावन्तः विद्यमानार्थाः। तत्र विद्यमानार्थाः इति उच्यते। विद्यमानार्थाः इत्यस्य वेदेन ज्ञायमानाः अर्थाः इत्यर्थः वर्णनीयः। ओके, विद्यमानार्थाः इत्युक्तौ ते एतावन्तः इति ये पदार्थाः अत्र निर्दिष्टाः वर्तन्ते, एतावन्तः ते विद्यमानार्थाः इत्युक्तौ वेदे प्रतिपाद्यमानाः इति इदानीम् अर्थं स्वीकुर्वन्तु। येषाम् अविपरीतज्ञानार्थम् इह उपदेशः। एतेषां पदार्थानां तत्त्वज्ञानं नाम अविपरीतज्ञानम् इति वदति। अविपरीतज्ञानार्थम् इह उपदेशः सोऽयम् अनवयवेन तन्त्रार्थम् उद्दिष्टो वेदितव्यः। तन्त्रार्थः उद्दिष्टः वेदितव्यः। तन्त्रशब्देन अत्र शास्त्रं विवक्ष्यते। सो उद्दिष्टो वेदितव्यः इत्यस्य अयमर्थः। तत्र वस्तुतः
अस्मिन् शास्त्रे किं किं प्रतिपाद्यते इति सम्भूय अत्र निर्देशः कृतः इत्यर्थः। ओके, अनवयवेन इत्युक्तौ सम्पूर्णतया इत्यर्थः। ओके, उद्दिष्टो वेदितव्यः। उद्देशः all that will be explained. केवलं नाम्ना संकीर्तनम् उद्देशः। उद्देशो नाम नाम्ना संकीर्तनम् उद्देशः। तत्र अन्यत् किमपि न वर्णितं, केवलम् एतेषां पदार्थानां नाम्ना संकीर्तनम् अत्र भवति इति कृत्वा उद्दिष्टो वेदितव्यः। अस्य तन्त्रार्थो नाम अस्य न्यायशास्त्रस्य अयमेव विषयः इति एतेषां पदार्थानां विवरणमेव अग्रे भविष्यति इति अभिप्रायेण एवं कथम्। इदानीं कश्चन प्रश्नः क्रियते। कः प्रश्नः इत्युक्तौ इदं तु दर्शनं न्यायदर्शनम् इति वदन्ति। अतः अत्र पृच्छति केवलं तत्र षोडशपदार्थानां तत्त्वज्ञानान् मोक्षः इति कथं भवता उच्यते? आत्मादेः खलु प्रमेयस्य तत्त्वज्ञानान् निःश्रेयसाधिगमः। मोक्षप्राप्तिः आत्मनः अवगमेन खलु भवति, एतेषां प्रमाणादीनाम् अवगमेन कथं भवति इति प्रश्नः क्रियते। आत्मादेः खलु प्रमेयस्य तत्त्वज्ञानान् निःश्रेयसाधिगमः। तच्च एतत् उत्तरसूत्रेण अनुद्यते। तत्र द्वितीयं सूत्रं मया उक्तं खलु, दुःखजन्मप्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायादपवर्गः इति। तत्र आभ्यां सूत्राभ्यां सह अस्माभिः विषयः अवगन्तव्यो भवति इति अत्र सूचयति। अत्र विशिष्य अत्र न प्रविशामि। तत्र तस्यापि संगतिः यथा भवति तथा वस्तुतः प्रमेयपदार्थेषु आत्मा शरीरम् इत्यादयः भवन्ति। तत्र प्रमाणं तत्र अस्माभिः उक्तं खलु, प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इति एकं सूत्रमस्ति। तद्वत् प्रमेयविषये 12 पदार्थाः परिगण्यन्ते। तत्र आत्मा शरीर इन्द्रिय मन इत्येवं रूपेण सर्वं तत्र भवति। एतत् इदानीं तिष्ठतु, अग्रिमं वाक्यं पठामः। हेयं तस्य निर्वर्तकं हानम् आत्यन्तिकं तस्य उपायः अधिगन्तव्यः इत्येतानि खलु 4 अर्थपदानि सम्यक् बुद्ध्वा निःश्रेयसम् अधिगच्छति इति कथयति। इदम् अवगन्तव्यम्। हेयं तस्य निर्वर्तकम्। योगसूत्राणि पठितानि वा केनचित्? पठितं? केवलं पेजेस् फ्लिप् कृतवान्। आदिमं सूत्रं योगानुशासनं, योगश्चित्तवृत्तिनिरोधः, तदा द्रष्टुः स्वरूपे अवस्थानं वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतीयः इत्येवं तत्र प्रकारान्तरेण वर्ण्यते। कुतः मया पृष्टं चेत् तत्र एकं सूत्रमस्ति, हेयं दुःखमनागतम्। अयं हि इति हेयम् अभवत् खलु। अयं हि इति हेयम् अभवत्। हि अयं त्याज्यम् इत्यर्थः। ओहात्यागे। इदानीं तत्र हेयं दुःखम् अनागतम् इति वदन्ति। तत्र हेयम् इति शब्देन दुःखं, तस्य निर्वर्तकम् इत्युक्तौ दुःखहेतुः। दुःखं दुःखहेतुः, उभयं त्याज्यं खलु। दुःखं दुःखहेतुः, उभयं त्याज्यम्। अतः हेयं तस्य निर्वर्तकम् इति वदति। एकः पदार्थः
अनन्तरं हानम् आत्यन्तिकम् ह्यः केनचित् पृष्टम् आत्यन्तिकशब्दः उक्तं खलु अत्यन्तशब्दात् ठञ् प्रत्ययः अत्यन्त इत्युक्तौ अपि वस्तुतः अन्तम् अतिक्रान्तः अत्यन्तः there is no limit transcending the limit see tat asmin asti iti atyantikam means this transcendence in terms of time atyantikam ityukto that which is not bounded by time ityasmin arthe nityam hanam atyantikam anantaram tasya upayah इति तृतीयः पदार्थः अधिगन्तव्यः इति चतुर्थः पदार्थः अधिगन्तव्यः इत्येतानि खलु चत्वारि अर्थपदानि सम्यक् बुद्ध्वा निःश्रेयसम् अधिगच्छति अत्र पश्यतु हेयं तस्य निर्वर्तकं दुःखं दुःखहेतुः एतदुभयम् अनन्तरं हानम् आत्यन्तिकम् इति वदति अत्र आत्यन्तिकं हानम् इत्यनेन वस्तुतः हानं normally we understand it as if you use the bhava pratyaya see so bhava nishpatti if you do it refers to the act of dropping jnanam iti uchyate ज्ञायते अनेन इति ज्ञानम् इति व्युत्पत्तिः उच्यते चेत् ज्ञायते अनेन इति ज्ञानम् तथा च अस्य करणव्युत्पत्तिः इत्युच्यते तथा उच्यते तथा क्रियते चेत् करणे ल्युट् तथा क्रियते चेत् किं भवति शास्त्रम् इति भवति येन ज्ञानं भवति ज्ञायते अनेन इत्युक्तौ अयं ग्रन्थः शास्त्रात् ज्ञानम् उत्पद्यते इति कृत्वा तथा व्युत्पत्तिः क्रियते चेत् एवम् अर्थः लभ्यते तद्वत् अत्र हानम् इत्यत्रापि कर्तुं शक्यते अनेन इति क्रियते चेत् इदानीं तत्र गीतायामस्ति खलु तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ इति वदति किं कार्यम् इत्यत्रापि तत् प्रमाणं किं न कार्यम् इत्यत्रापि तत् प्रमाणं तद्वत् अत्र शास्त्रमेव प्रमाणं किं हेयम् इत्यत्रापि तद्वत् अत्र अग्रे वदामि पश्यतु हानम् आत्यन्तिकं तस्य उपायः अनन्तरम् अधिगन्तव्यः अस्य व्याख्याम् अग्रे अहं सूचयिष्यामि इत्येतानि खलु चत्वारि अर्थपदानि सम्यक् बुद्ध्वा निःश्रेयसम् अधिगच्छति एतत् चतुष्टयं स्मरतु इदानीम् उद्योतकरव्याख्यायां गच्छामः वदामि तत्र गच्छतु उद्योतकरव्याख्यायां अहं दर्शयामि You go there where we left the third page I think. पुटद्वयं दृष्टं इदानीं पश्यतु तत्र एते एव चत्वारः पदार्थाः अत्र गृहीताः हेयं हानम् उपायः अधिगन्तव्यः इति तत्र निर्दिष्टं खलु तत्र हेयहान उपाय अधिगन्तव्यभेदात् चत्वारि अर्थपदानि इत्युक्तौ एतत् ज्ञातव्यम् अर्थपदानि इत्युक्तौ अर्थपदबोध्यानि इत्यर्थः तत्र पद्यते मीन्स् ज्ञायते अर्थपदानि इति व्याख्यायाम् एवं भवति
अर्थपदबोध्यानि तत्र अग्रे पश्यतु हेयं दुःखं तद्धेतुश्च हेयं दुःखं तद्धेतुश्च उभयं हेयं भवति ओके तत्र प्राप्यं सुखं सुखहेतुश्च ओके हेयं दुःखं दुःखहेतुः तत्र दुःखम् उक्तम् ओके किं दुःखम् इत्युक्तौ प्रतिकूलवेदनीयं दुःखम् अपि च अत्र दुःखम् उक्तम् इत्युक्तौ तत्र 21 पदार्थाः तत्र निर्दिष्टाः 21 भेदयुक्ताः इति तत्सर्वम् उक्तम् अनन्तरं दुःखहेतुः दुःखहेतुः किम् इत्युक्तौ अत्र कथयति अविद्यातृष्णे धर्माधर्मौ इट्स् इण्ट्रेस्टिङ्ग् तत्र दुःखहेतुः ignorance if it is there to just kill us okay अतएव विद्यायां रुचिः अज्ञानस्य त्यागे स्वतः प्रवृत्तिः तत्र अज्ञानस्य सत्त्वे दुःखम् अविद्या दुःखहेतुः at various levels I am taking okay avidya dukha hetu okay then trishna api dukha hetu it is far more worse okay avidya trishne iti loke anantaram kathayati dharma dharmau tadapi kutah dharma dharmau ityuktau अत्र यावता धर्माधर्मो भवतः तावता तदनुभोगार्थं शरीरस्य प्राप्तिः भवति यावता शरीरस्य प्राप्तिर्भवति तावता संसारस्य अनुभवः भवति इति कृत्वा धर्माधर्मौ अपि दुःखहेतुः अविद्यातृष्णे दुःखहेतुः धर्माधर्मौ अपि दुःखहेतुः अनन्तरं पश्यतु हानम् हानम् इत्यस्य तत्त्वज्ञानम् इति अर्थः वर्तते कथं हीयते अनेन इति सो by knowing you drop ज्ञातं वा अतः हानम् इत्यस्य तत्त्वज्ञानम् इत्यर्थः अत्र वर्ण्यते अग्रे च तत् पुनः यथा what is this तत्त्वज्ञानं means he is explaining okay? तत् पुनः यथावस्थितपदार्थाधिगतिः ज्ञातं वा तत्त्वज्ञानम् इति तत्र किं नाम तत्त्वम् इति तत्र पृष्टं खलु ततः सद्भावः असतस्य असद्भावः इति तदेव अत्र प्रकारान्तरेण उच्यते यथावस्थितपदार्थ अधिगतिः पदार्थः यथा भवति तथा अधिगमः भवति चेत् तत्त्वज्ञानं यथावस्थितपदार्थ अवगतिः यथावस्थितपदार्थावगतिः अनन्तरं तच्च प्रमाणम् उपायः शास्त्रम् तदप्युक्तम् अधिगन्तव्यः अपवर्गः अधिगन्तव्यः means that which is to be obtained इत्यर्थः अधिगन्तव्यः अपवर्गः स पुनः आत्यन्तिकी दुःखाभावः आत्यन्तिकः दुःखाभावः दुःखाभावः एतस्मिंश्च चतुर्वर्गे प्रमाणस्य प्राधान्यप्रदर्शनार्थं चेति तत्र प्रमाणस्य प्राधान्यप्रदर्शनम् इति मया ह्यः उक्तं तत्र प्रमाता प्रमितिः प्रमेयं प्रमाणम् इति यत्र प्रमाणस्य प्राधान्यप्रदर्शनार्थम् इदं शास्त्रं प्रवृत्तम् तत्र अत्र पृच्छति कथं पुनः अनेन वाक्येन प्रमाणाचतुर्वर्गः प्रदर्श्यते
इति प्रमाणप्रमेय अधिगतयः श्रुतिगम्याः प्रमाता तन्नान्तरीयकात्। इदानीं नान्तरीयकम् इति प्रयोगः अस्माभिः दृष्टः। तत्र प्रथमतः इदं सूत्रं मनसि निधाय तत्रैव इदानीं बहुधा विचारः एतैः क्रियते। तत्र प्रथमसूत्रे बहवो विचाराः अग्रे भविष्यन्ति, परन्तु एतैः सम्प्रति किं पृच्छ्यते इत्युक्तौ एते चत्वारः पदार्थाः अत्र निर्दिष्टाः। तद् निर्दिष्टेषु पदार्थेष्वपि इदं प्रथमतया प्रमाणपदार्थो निर्दिष्टः इति कृत्वा तेन प्रमाणस्य प्राधान्यं सूचितम् इति कथयति। अग्रे च इदानीं तत्र एते चत्वारः पदार्थाः इत्युक्तौ तत्र शास्त्रं तस्य विषयः इति सम्बन्धादिकं मया सूचितं ह्यः। अत्र पृच्छति कथं पुनः वाक्येन प्रमाणादिचतुर्वर्गः प्रदर्श्यते इति। तत्र चतुर्वर्गः प्रदर्श्यते इत्यत्र प्रमाणप्रमेय अधिगतयः। तत्र सूत्रेण प्रमाणं प्रमेयः अनन्तरं किं प्राप्यम् इत्यपि निर्दिष्टं। सूत्रे एव निर्देशः वर्तते निःश्रेयसमिति। श्रुतिगम्याः श्रुतिगम्याः इत्युक्तौ वचनेनैव एतत् सर्वं ज्ञातुं शक्यते। तत्र प्रमाता तु न निर्दिष्टः इत्यर्थं वदति तन्नान्तरीयकत्वात्। एते पदार्थाः यदि भवन्ति तर्हि प्रमातारं विना एते न भवन्ति इति कृत्वा तदपि सूचितम् इति अस्माभिः ग्राह्यम् इत्यभिप्रायेण एतत् कथनम्। इदानीं कश्चन विचारः अत्र वर्तते। न हि प्रमातारमन्तरेण प्रमाणं सम्भवति। यः पृष्टं खलु, न हि प्रमातारमन्तरेण एतत् सम्भवति इति आशंका क्रियते। प्रमाणं सम्भवति। तदिदं वाक्यम् अवयवशः उपन्यस्य वर्ण्यते। अवयवशः उपन्यस्य वर्ण्यते इत्यस्य तदिदं वाक्यम् इत्युक्तौ प्रथमं वाक्यं। प्रथमं वाक्यं तु प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति खलु। तदिदं वाक्यम् अवयवशः तदेव खलु वदति। तदिदं वाक्यम् अवयवशः उपन्यस्य वर्ण्यते। अत्र पश्यतु कश्चन विचारः रमणीयः अस्ति। तत्र प्रमाणतः इति कश्चन दोषः। इट् शुड् बि either तसेर् वचनम् or it should be तसि वचनम्। तत्र प्रमाणतः इत्यत्र कः प्रत्ययः ज्ञायते वा? ग्रामतः आगच्छति वर्तते खलु। तत्र तसि इति तसेर् वचनम् इति स्यात् अथवा तसि वचनम् इत्यपि भवितुमर्हति समासे कृते। तसेर् वचनम् तत्र पश्यतु वचन विभक्ति तसेर् वचनं यू कैन से तसेः वचनं तसेर् वचनं संधिः or if you do samasa तसि वचनं either of the way is okay. See वचन तसेर् वचनं वचन विभक्ति व्याप्ति ज्ञापनार्थम. So this has to be carefully understood. वचन विभक्ति व्याप्ति ज्ञापनार्थम इति कथयति. अतः च वचनस्य व्याप्तिः विभक्तेश्च व्याप्ति ज्ञापनार्थम तसेर् वचनं. तत्र
प्रमाणतः अर्थप्रतिपत्तिः इत्यत्र कोऽर्थः तसेः पञ्चम्यर्थः पञ्चमी विभक्त्यर्थः तत्र च हेतौ पञ्चमी इति अस्माभिः सूचितं फ्रॉम दिस यू नो थ्रू दिस यू नो इत्यस्मिन् अर्थे हेतौ पञ्चमी अत्र पश्यतु वचन विभक्ति व्याप्ति ज्ञापनार्थम् इति सूत्रभूतं वाक्यं वचनस्य व्याप्तिः विभक्तेश्च व्याप्ति व्याप्ति इत्युक्तौ पर्वेडिक् इत्यस्मिन् अर्थे सो वचनस्य व्याप्तिः इत्युक्तौ एकवचनस्य वा द्विवचनस्य वा बहुवचनस्य वा ग्रहणं भवितुम् अर्हति इत्यभिप्रायेण वचनस्य व्याप्तिः इति कथ्यते इदानीं तत्र तृतीयायाः अपि हेत्वर्थः वर्तते ट्रू इति इदानीं प्रमाणेन अर्थप्रतिपत्तिः इति वक्तुं शक्यते प्रमाणतः अर्थप्रतिपत्तिः प्रमाणेन अर्थप्रतिपत्तिः इति वक्तुं शक्यते तत्र उभयथापि एक एव अर्थः अस्माभिः गृह्यते तर्हि कुतः शास्त्रकृता प्रमाणेन अर्थप्रतिपत्तिः इति अनुक्त्वा प्रमाणतः अर्थप्रतिपत्तिः इति उच्यते इति सूचयितुं तत्र एवं विचारम् आरभते अत्र पश्यतु वचनविभक्तिव्याप्तिज्ञापनार्थम् इति कोऽर्थः इदानीम् एक एव विषयः मया अवगम्यते स च विषयः बहुभिः प्रमाणैः अवगन्तुं शक्यते न वा अवगन्तुं शक्यते इदानीं प्रत्यक्षतः नाम किं सुनीता सुनीता अत्र कक्षायाम् अस्ति इति दृष्ट्वा अहं वक्तुं शक्नोमि अनन्तरं कदाचित् यदि सिग्नेचर् भवति तेनापि अवगन्तुं शक्यते अथवा सुनीतायाः वचनम् अन्येन बहिश्चेन श्रूयते इदानीं तव वाणी सम्यक् तेन अवगम्यते चेत् सा अत्र कक्षायाम् अस्ति इत्यपि अवगन्तुं शक्यते अथवा तत्र सुनीता तत्र नास्ति अतः अत्रैव भविष्यति इत्यपि कदाचित् कदा इत्यनेनापि प्रमाणेन तथा च बहुभिः प्रमाणैः एको विषयः अवगन्तुं शक्यते तथा च प्रमाणेन इति उच्यते चेत् तर्हि एकेनैव प्रमाणेन इति उक्तं स्यात् अतः तसेः प्रयोगे तत्र प्रमाणतः इति प्रयोगे कृते अतएव वचनस्य व्याप्तिः वचनव्याप्तिः इत्युक्तौ so it can represent one or many अतः वचनव्याप्ति ज्ञापनार्थं ज्ञापनं means indicate in order to indicate एवमेव विभक्तिव्याप्ति ज्ञापनार्थम् इति विभक्तिव्याप्तिः इत्यत्र तस्यैव तत्र अग्रे वर्णनं भविष्यति तत्र पश्यतु प्रमाणतः अग्रे इति इयं निमित्तपञ्चमी निमित्तपञ्चमी इत्युक्तौ कोऽर्थः हेतुः इत्येव अर्थः हेतौ पञ्चमी इति बोधयितुं निमित्तपञ्चमी इत्युच्यते तत्र निमित्तपञ्चमी अस्य अभिधानं वचनव्याप्त्यर्थं विभक्तिव्याप्त्यर्थं च इति तस्यैव वाक्यस्य अग्रे विस्तारः क्रियते तत्र सूत्रभूतं वाक्यं प्रमाणतः इति तसेर्वचनं वचनविभक्तिज्ञापनार्थम् इत्युक्त्वा तस्यैव अर्थं वर्णयति किं वर्णयति प्रमाणतः इति निमित्तपञ्चमी अस्य अभिधानं वचनव्याप्त्यर्थं विभक्तिव्याप्त्यर्थं च कथं पुनः पंचमी व्यतिरेकेण तसिर्लभ्यते कथं पुनः इदानीं प्रश्नः किमुक्तम् अत्र किमुक्तं वचनव्याप्त्यर्थं
विभक्तिव्याप्त्यर्थं च इति खलु उक्तम्। अत्र इदानीं प्रश्नः क्रियते, विभक्तिव्याप्तिः इत्युक्तौ कोऽर्थः? पञ्चमीं परित्यज्य अन्यापि विभक्तिः अत्र भवितुम् अर्हति इत्येव खलु। एकवचनं परित्यज्य द्विवचन बहुवचने अपि धर्तुं शक्यते इति वक्तुं वचनव्याप्तिः इत्युक्तं। तद्वत् अत्र विभक्तिव्याप्तिः इति उच्यते चेत् पञ्चमी व्यतिरेकेण कथं तसिः लभ्यते? पञ्चम्यर्थे खलु लोके भवति इति प्रश्नः। कथं पुनः पञ्चमी व्यतिरेकेण तसिर्लभ्यते इत्यत आह आद्यादावुपसङ्ख्याम् इति तत्र शास्त्रे एव तत्र एवं लभ्यते इति उक्तमस्ति। अतः तत् किं सिद्धं भवति? वचनं व्याप्त्या सम्प्लवः व्यवस्था च। इदानीं भवता एतद् उच्यते, तेन को लाभः? एवं महता परिकरबद्धेन तत्र भवता व्याख्या क्रियते, तेन को लाभः? तत् किं सिद्धं भवति? वचनव्याप्त्या किं सिद्ध्यति इत्युक्तौ सम्प्लवः व्यवस्था च। इति इण्ट्रेस्टिङ्ग्। सम्प्लवः व्यवस्था। सम्प्लवशब्दः कुत्र आयाति? गीतायाम् आयाति। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके इत्यादि। सर्वतः सम्प्लुतोदके इट इज जस्ट स्प्रेड एवरीवेयर इत्यर्थः। तत्र सम्प्लुतः तत्र पश्यतु, एकत्र न तिष्ठति बहुत्र वर्तते इत्यत्र सम्प्लवः इति प्रयोगः। व्यवस्था इत्युक्तौ अत्रैव तिष्ठति इत्यत्र व्यवस्था। अतः अत्र कथयति, वचनं व्याप्त्या सम्प्लवः व्यवस्था च। कथं सम्प्लवः? प्रमाणेन प्रमाणाभ्यां प्रमाणैः प्रतिपत्तिः इति सम्प्लवो गम्यते। प्रमाणेन प्रमाणाभ्यां प्रमाणैः इति अर्थः अस्माभिः प्रमाणतः इत्यस्मात् तसेः प्रयोगात् ग्रहीतुं शक्यते इति सम्प्लवः। प्रमाणेनैव इति व्यवस्था। So how? See, this is to be understood. मया एकः दृष्टान्तः उक्तः। सुनीतायाः अत्र सत्त्वम् इति मया गृहीतम्। इदानीं सुनीतायाः रूपम् इति मया उच्यते। तत् बहुभिः प्रमाणैः भवति वा? एकमेव प्रमाणं, चक्षुरिन्द्रियद्वारा दर्शनेनैव इति ज्ञायते वा? तत्र प्रमाणेन इदानीम् अधिगन्तव्यो विषयः कः इति प्रथमतः मनसि निधाय तदनन्तरम् आलोचना कार्या। तत्र सत्त्वम् इति अस्माभिः उच्यते चेत् तद् बहुभिः प्रमाणैः भवितुम् अर्हति। परन्तु रूपम् इति मया उच्यते चेत् तदानीम् एकमेव प्रमाणं स्यात्। अतः वदति तत्र तसेः प्रयोगात् प्रमाणेन इत्यपि वक्तुं शक्यते, प्रमाणैः इत्यपि वक्तुं शक्यते। इति यद्वा तद्वा यथोचितम् अस्माभिः धर्तुं शक्यते। अतः अत्र कथयति, प्रयोजनं किं? तत् किं सिद्धं भवति इत्युक्तौ वचनव्याप्त्या सम्प्लवः व्यवस्था च उभयं सिद्ध्यति। सम्प्लवः व्यवस्था च प्रमाणेन प्रमाणाभ्यां प्रमाणैः प्रतिपत्तिः इति सम्प्लवो गम्यते। प्रमाणेनैव इति व्यवस्था। अनन्तरं कथयति, विभक्तिव्याप्त्या
हेतुकरणभावः हेतुकरणभावः इति हेतुकरणभावः इति उच्यते। कः अर्थः? तत्र सूत्रमेकमस्ति खलु, साधकतमं करणं सूत्रमस्ति। हेतुः करणम् इति कदा प्रयोगः क्रियते? हेतुः इति कारणशब्दस्य पर्यायशब्दः इति सामान्यतः अस्माभिः अवगम्यते। कार्यकारणभावः, हेतुहेतुभावः इत्यादि उच्यते। अपि च शास्त्रे, अस्मिन् शास्त्रे मया उक्तं तत्र असाधारणं कारणं करणम् इति उच्यते। अत्र हेतुकरणभावः इति कथनेन तत्र कार्ये यदा अन्वयः भवति तदा करणशब्देन अभिधानम्। कार्यं विना अस्य उद्भवे अस्य आवश्यकता अस्ति चेत् तदा हेतुशब्देन अभिधीयते। इदानीम् अङ्गुलीयकम् अस्ति, अङ्गुलीयकं कार्यं, तत्र सुवर्णम् अत्र हेतुः, ज्ञायते वा? तत्र हेतुः इति वक्तुं शक्यते। तत्र कार्ये यदि अन्तर्भावः भवति तदानीं कारणम् इति शब्देन तत्र एका कारिकापि वस्तुतः वर्तते। अहं वदामि कारिकां। द्रव्यादिविषयो हेतुः कारकं नियतक्रियम् अनाश्रिते तु व्यापारे निमित्तं हेतुरुच्यते। अनाश्रिते तु व्यापारे, व्यापारो नाम कार्ये अन्वयः। तत्र कार्ये अन्वयः यत्र न भवति तत्र हेतुशब्देन सामान्यतो व्यवहारः, परन्तु करणशब्देन यदा व्यवहारः क्रियते तदा कार्ये अन्वयो भवति इत्यर्थः। एतावता इदानीं तत्र किमुक्तं भवति? अत्र विभक्तिव्याप्त्या हेतुकरणभावः इति कथयति। तत्र पश्यतु, प्रमाणात् अर्थादिगतिः भवति इति हेतुत्वं प्रमाणेन अर्थं साधयति इति साधकतमत्वात् करणार्थः। तत्र उभयम् अत्र अस्माभिः इदानीं तत्र ज्ञानक्रिया या वर्तते, तत्र प्रमाणेन जानाति इति खलु अर्थप्रतिपत्तिः इति। अर्थप्रतिपत्तिः इति या क्रिया, ज्ञानप्राप्तिरूपा क्रिया, तत्र करणभावः विवक्षितः इति कृत्वा एवं व्याख्यां करोति। तत्र प्रमाणेन अर्थं साधयति इति साधकतमत्वात् करणार्थः। संप्लव अनुपपत्तिः विशिष्टविषयात् इति चेत् न अनभ्युपगमात्। ओहो, इदानीं कः समयः? समयः अभवत्। इदानीमेव। तर्हि अयं विचारः अग्रे अस्माभिः गृह्यते। कश्चन गभीरः विचारः अत्र अस्ति। भोजनानन्तरं